स्वागतम। मुंबई विद्यापीठस्य संस्कृत विभागस्य स्थापना 3-6-9 क्रिस्ताब्दे जानेवारी मासस्य 2 दिनाङ्के अभवत्। अतः वर्षमिदं विभागस्य हिरकवर्षम्। तदर्थं विभागेन आयोजितः अस्ति अयं हिरकमहोत्सवः। अहं पुनरेकवारम् अस्मिन् कार्यक्रमे सर्वेषां स्वागतं व्याहरामि। अहं सर्वेभ्यः मान्यवरेभ्यः निवेदयामि यत् भवन्तः सर्वे कृपया व्यासपीठे आगत्य आसनग्रहणं कुर्वन्तु। माननीयः डॉक्टर वरखेडी महोदयः, आदरणीयः कुलगुरुः केन्द्रीय संस्कृत विश्वविद्यालयः, माननीयः डॉक्टर रवीन्द्र कुलकर्णी महोदयः, आदरणीयः कुलगुरुः मुंबई विश्वविद्यालयः, डॉक्टर शकुन्तला गावड़े महोदया, अस्माकं विभागस्य प्रमुखा तथा सहायिका प्राध्यापिका, डॉक्टर माधवी नरसाय महोदया, अस्माकं विभागस्य सहयोगी प्राध्यापिका, डॉक्टर सुचित्रा ताजणे महोदया, अस्माकं विभागस्य सहयोगी प्राध्यापिका, अस्माकं कुलगुरवः डॉक्टर रवीन्द्र कुलकर्णी महाभागाः कार्यव्यस्तता कारणात् इदानीं नागताः। तथापि वर्यैः विभागस्य कृते शुभाशयाः प्रेषिताः। अनुगृहीताः खलु वयम्। धन्यवादाः। कार्यक्रमस्य प्रारम्भः मुंबई विश्वविद्यापीठस्य गीतेन यदि क्रियते तर्हि उचितं खलु। अहं गीतं प्रस्तौतुं प्रार्थये। मुंबई विश्वविद्यापीठस्य गीतम्। कलाशास्त्र
सुश्राव्यं खलु अस्माकं विद्यापीठस्य गीतम्। मङ्गलचरणेन एव कार्यक्रमस्य प्रारम्भः स्यात् तर्हि अहं संस्कृतविभागस्य संशोधनसहायिकां डॉक्टर मेधा देशपाण्डे महोदयां मङ्गलकरणार्थम् आह्वयामि। श्रीमच्छङ्कर देशिकेन्द्र भगवत् सम्पूजितामुत्तमा लक्ष्म्यादित्रित यान्वितां सुखमयीं श्रीचक्रयन्त्रस्थितां विश्वोत्पत्ति लयस्थितिं विदधति श्रीराजराजेश्वरी शृङ्गेरीपुरवासिनी भगवती श्रीशारदाम्बां भजे। द्वैताद्वैतमतानुयाय्यभिमतां विद्वद्वरैर्वन्दिता सर्वैर्दर्शन संग्रहैर्विरचित ख्यातः कणन्नूपुरा मोहद्भान्त विनाशिनीं कलिमला प्रध्वंसिनीं तारिणीं शृङ्गेरीपुरवासिनीं भगवतीं श्रीशारदाम्बां भजे। वेदोद्यान विहारिणीम् उपनिषत् तत्त्वार्थसंरक्षिणीं नानाशास्त्र कलापिनीं मुखलसत् ब्रह्मप्रभाशोभिनीं तुङ्गातीर समुल्लसद्वनभुवां सौन्दर्यमास्वादिनीं शृङ्गेरीपुरवासिनीं भगवतीं श्रीशारदाम्बां भजे। भावाकर्षक हेमकान्तिमतुलां दिव्यप्रभाभास्वरां भक्तानां वरदायिनीं शुभकरीं सच्चित्सुखान्दोलिनीं सर्वापन्नगवज्रसन्निभपदां वन्द्यां जगन्मातरं शृङ्गेरीपुरवासिनीं भगवतीं श्रीशारदाम्बां भजे। शृङ्गेरीपुरवासिनीं भगवतीं श्रीशारदाम्बां भजे। श्रीशारदाम्बां भजे। धन्यवादाः मेधा महोदय। दीपप्रज्वलनं कृत्वा अस्य कार्यक्रमस्य औपचारिकम् उद्घाटनं कर्तुम् अहं सर्वान् मान्यवरान् प्रार्थये।
श्रीगुरुभ्यो नमः। हरिः ॐ। अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा। सूर्योज्योतिर्ज्योतिः सूर्यः स्वाहा। अग्निर्वरचोज्योतिर्वरचः स्वाहा। सूर्योवर्चोज्योतिर्वरचः स्वाहा। ज्योतिः सूर्यः सूर्योज्योतिः स्वाहा। हरिः ॐ। धन्यवादाः। अहं विभागप्रमुखां डॉक्टर शकुन्तला गावडे महोदयां प्रार्थये यत् कृपया अस्माकं प्रमुखातिथीनां वर्खेडी महोदयानां स्वागतं करोतु। धन्यवादाः। अधुना स्वागतपरं भाषणार्थं तथा च विभागस्य वार्षिकवृत्तपठनार्थं विभागप्रमुखां मान्यां डॉक्टर शकुन्तला महोदयां प्रार्थये। नमो नमः। स्वागतं सर्वेभ्यः हार्दं स्वागतम्। अयि मान्याः अतिथिपदम् अलङ्कुर्वाणाः परमादरणीयाः विद्वद्वरेण्याः केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलगुरवः प्राध्यापकः श्रीनिवास वर्खेडी महोदयाः, मुम्बै विद्यापीठस्य कुलगुरवः आदरणीयाः प्राध्यापकः रवीन्द्रकुलकर्णी महाभागाः तथा च हिरकोत्सवेऽस्मिन् समुपस्थिताः ज्येष्ठाः प्राध्यापकाः, अभ्यागताः विद्वद्वरेण्याः, प्रियाः छात्राः, संस्कृतानुरागिणः सर्वेभ्यो भूयांसि नमांसि तथा च हार्दं स्वागतम्। कार्यक्रमस्य प्रमुखातिथिरूपेण विराजमानाः श्रीनिवास वर्खेडी महाभागाः सपदि अस्माकं निमन्त्रणं स्वीकृत्य सोत्साहम् अत्र समागताः। अत्र भवद्भ्यः हार्दं स्वागतम्। महोदयैः न केवलम् अस्माकं निमन्त्रणः स्वीकृतः, अपि तु अनुदानसाहाय्यः अपि दत्तः। महोदयानां प्रेरणया एव अस्माभिः महाराष्ट्रे संस्कृताध्ययन चर्चासत्रस्य आयोजनं कृतम्। अस्माकं प्रेरणास्रोतसः आदरणीयाः कुलगुरुमहोदयाः कार्यव्यापृत्वात् अत्र उपस्थिताः न सन्ति, तथापि संस्कृतविभागं प्रति तथा च संस्कृतविषये तेषां विशेषः स्नेहः, तस्मात् वयं सर्वे तान् प्रति कृतज्ञतां प्रकटीकुर्मः। अत्र विभागस्य भूतपूर्वप्राध्यापकाः, पूर्वविभागप्रमुखाः, अभ्यागतप्राध्यापकाः अपि उपस्थिताः सन्ति। डॉक्टर गौरी माहुलीकर महोदया, डॉक्टर सिद्धार्थ वाकणकर महोदयः, डॉक्टर विजय पंड्या महोदयः, डॉक्टर उर्मी शाह महोदया, डॉक्टर वीणा लोंढे महोदया, डॉक्टर परिणीता देशपांडे महोदया, डॉक्टर कला आचार्य महोदया, डॉक्टर ललिता नामजोशी महोदया, डॉक्टर गिरीश जानी महोदयः, पंडित प्रभाकर भातखंडे महोदयः सर्वेभ्यः नमांसि हार्दं स्वागतं च। हिरक महोत्सवेऽस्मिन् समुपस्थितेभ्यः सर्वेभ्यः हार्दं स्वागतं व्याहरामि। संस्कृतविभागस्य षष्ट्यब्दिपूर्तिः नाम संस्कृतविभागस्य तथा च मुम्बै विद्यापीठस्य कृते अपि अभिमानस्य परममोदस्य विषयः। संस्कृतविभागस्य वृक्षः क्रिस्ताब्दस्य 19तमे 63 प्रादुर्भवत्। प्राध्यापक वेलणकर, प्राध्यापक मायणकर, प्राध्यापकः सदाशिव डांगे, प्राध्यापिका सिंधू डांगे, प्राध्यापिका अलका बाकरे, प्राध्यापिका उमा वैद्य, प्राध्यापिका गौरी माहुलीकर एते ऋषिवराः इव विद्वांसः विदुष्यः च संस्कृतविभागस्य पदं विभूषितवन्तः। सर्वेषां भूरि परिश्रमेण संस्कृतविभागस्य बहुशाकः वृक्षः कुसुमफलान्वितश्च।
संस्कृतविभागस्य आलेखः विकासस्य आलेखः उन्नतिशीलः एव वर्तते। तथापि तस्य उल्लेखनीयानां विषयाणां विवरणम् अत्र मया प्रस्तूयते। मुम्बै विद्यापीठस्य संस्कृतविभागः नैरन्तर्येण संस्कृतस्य अध्यापने संशोधने च रतः। विभागे अधुना 5 पदव्युत्तर अभ्यासक्रमाः तथा च 9 अंशकालीनाः पाठ्यक्रमाः प्रचलन्ति। संस्कृतभाषाधारिताः अभ्यासक्रमाः तु वर्तन्ते, अपि तु आन्तरविद्याशाखीयाः पाठ्यक्रमाः अपि सन्ति। तौलनीकपुराकथाः, भक्ति, रहस्यवादः, भगवद्गीता, हस्तलिखितशास्त्रं, योगशास्त्रम्, अर्थशास्त्रम् आदयः। एमए संस्कृत अभ्यासक्रमे वेद, वेदांत, अलंकार, व्याकरण, प्राचीन भारतीय राजनीतिः, आर्ष महाकाव्ये पुराणानि च, अभिजात संस्कृत साहित्यम् एते पर्यायाः छात्रेभ्यः वर्तन्ते। We have 5 master degrees program: Sanskrit, Yoga Shastra, Epics and Puranas, and Classical Sanskrit Literature. We have certificate course, diploma course, and advanced diploma course in Sanskrit, PG diploma in mythology, mysticism, diploma in Bhagavad Gita, and diploma in Bhakti, also diploma in manuscriptology as well. संस्कृत विभागेन संशोधनपराणि पुस्तकानि प्रकाशितानि. Department has published number of books including Facets of Femininity, Gauri Gauravam, Animals and Birds in Sanskrit Literature, Emerging Trends in Sanskrit Literature, Governance in Ancient India, Ultimate in Ancient Indian Thought and Discipline, Sacrifice in India, Concept and Evolution, etc. संस्कृत विभागेन UGC UP योजनायां 2 प्रकल्पे पूरिते. Digital preservation of Pamlik manuscripts in collaboration with the Department of Library Science, and Theological Discourse for Peaceful Coexistence through Text Analysis. It was with the collaboration of Arabic and Philosophy Department. महाराष्ट्र राज्य विश्वकोश निर्मिति मंडलस्य ज्ञानमण्डलयोः कार्यभारः अपि संस्कृत विभागेन सुष्ठु निर्व्यूढः। भारतीय धर्मतत्त्वज्ञानं तथा च जागतिक धर्मतत्त्वज्ञानं एतयोः विभागयोः लेखानां कार्यं संस्कृत विभागस्य नेतृत्वे सम्पन्नम्। संस्कृत विभागे UGC समित्याः ICPR तथा च मुम्बै विद्यापीठस्य लघु संशोधन अनुदानैः नैके संशोधन प्रकल्पाः सम्पन्नाः. To name a few: Philosophy of the Bhagavata Purana, a study of 2 Marathi commentaries, a study of 2 Atharva Veda Parishishtas, Govardhana Mahatmya, a philosophical and sociological exegesis, exploring the meaning of Bhagavata Purana through narrative analysis, critical study of Shivaraja Abhisheka Prayogaha, Sanskrit thesaurus on mobile, that is Sanskrit Shabda Lahari, an in-depth study of values reflected in Sanskrit religious works, environmental thought in Sanskrit literature, Sanskrit Pali Ardhamagadhi sentence construction, a comparative study, Chaitya, a mode of subaltern worship, a study of values reflected in the Puranic stories, Arthavada, a study in Vedic ritual reasoning, and a motive index of Puranas. Department has conducted many national and international seminars and workshops on different topics related to Sanskrit. We had collaborations with Rutayan, Millennium India Foundation, Delhi, Bhakti Vedanta Research Center, Renaissance Universal, Atharvan Educational Trust, and Shemaru. संस्कृत विभागतः प्रतिवर्षं राष्ट्रीयस्य वा अन्ताराष्ट्रीयस्य चर्चासत्रस्य आयोजनं क्रियते. नानाविध विषयान् अधिकृत्य चर्चासत्राणि आयोजितानि. प्रतिवर्षं संस्कृतदिनस्य आयोजनं विभागः करोति. संस्कृतविषयकाणां विविधानां कार्यक्रमाणाम् आयोजनं तथा संस्कृतसप्ताहे विविधविद्वज्जनानां व्याख्यानानि वयम् आयोजयामः. संस्कृतविभागेन ऋतायनसंस्थया सह प्राध्यापकः सदाशिव डाङ्गे जन्मशताब्दी महोत्सवनिमित्तेन नानाविधव्याख्यानशृङ्खलानाम् आयोजनं कृतम्. सदाशिव डाङ्गे महोदयानां भारतविद्यायां योगदानम् एतेन चर्चासत्रेण डाङ्गे जन्मशताब्दिवर्षस्य समापनं जातम्. अधुना संस्कृतविभागेन हिरकमहोत्सवमनुलक्ष्य आयोजितानां कार्यक्रमाणां वृत्तं प्रस्तौमि.
नानाविधैः शैक्षणिककार्यक्रमैः एतं वर्षं विभागस्य षष्ट्यब्दिपूर्तिं सभाजयामः। हीरकमहोत्सवस्य उद्घाटनं विभागस्य भूतपूर्वविभागप्रमुखायाः गौरी माहुलीकर महोदयायाः हस्ताभ्याम् अजायत। जानेवारी मासे संशोधनपद्धतिम् अनुसृत्य आयोजितया कार्यशालया हीरकमहोत्सवस्य प्रारम्भः अभवत्। तस्मिन् एव दिवसे हीरकमहोत्सवस्य बोधचिह्नमपि प्रकाशितम्। संस्कृतं जनाय इति विभागस्य बोधवाक्यमस्ति। तमेवानुसरन् संस्कृतभाषायाः प्रचाराय प्रसाराय च KG to PG इति न्यायेन संस्कृतविभागः ऋतायनसंस्था तथा च इण्डियन् एजुकेशन् सोसैटी संस्थायाः संस्कृतकेन्द्रं मिलित्वा कथाकथनस्पर्धायाः आयोजनं प्रतिवर्षं करोति। एतस्मिन् वर्षे स्पर्धा श्रावणमासस्य पौर्णिमायाम् एव अभवत्। 400 छात्रैः स्पर्धायाः कृते पञ्जीकरणं कृतम्। हीरकमहोत्सववर्षे विद्वज्जनैः नानाविधविषयेषु व्याख्यानानि प्रदत्तानि। ऋषिहुड् विद्यापीठस्य अधिष्ठाता सम्पदानन्दमिश्रमहोदयः संस्कृतस्य मन्त्रं तन्त्रं च म्याजिक् एण्ड् लाजिक् आफ् संस्कृत विषयम् अधिकृत्य व्याख्यानं दत्तवान्। संस्कृतभाषाध्ययनस्य लाभाः कथं शास्त्राधारिताः एतस्य सुष्ठु विवेचनं महोदयेन स्वव्याख्याने कृतम्। शोधावरी संशोधनपत्रिकायाः सहाय्येन संस्कृतविभागेन प्राध्यापकः राधावल्लभ त्रिपाठी महोदयस्य प्राचीनभारतीयविदुषः इति व्याख्यानम् आयोजितम्। प्राचीनकालादारभ्य आधुनिककालपर्यन्तं संस्कृतसाहित्ये विदुषीणां विद्यमानं चित्रणं महोदयेन प्रस्तुतम्। हस्तलिखितशास्त्रे संशोधनस्य तथा च उपजीविकायाः अवकाशाः दट् इस् रिसर्च् एण्ड् करियर् अपर्चुनिटीस् इन् म्यानुस्क्रिप्टालजि एतस्य विषयस्य उपरि प्राध्यापकः सिद्धार्थवाकणकर महोदयः व्याख्यानं दत्तवान्। IIT मुम्बईतः प्राध्यापकः मल्हारकुलकर्णी महोदयः संस्कृतभाषाध्ययनस्य दिशा इति विषयम् अनुलक्ष्य मार्गदर्शनं संस्कृतदिनस्य कार्यक्रमे कृतवान्। मुम्बई विद्यापीठस्य संस्कृतविभागेन अन्यविभागैः सह मिलित्वा चर्चासत्राणि अपि आयोजितानि। संस्कृतविभागेन शोधावरी पत्रिकयाः सह मिलित्वा श्री आनन्दमूर्तीणां साहित्ये नवमानवतावादः एतं विषयम् अनुसृत्य राष्ट्रीयचर्चासत्रस्य आयोजनं मार्च मासे कृतम्। संस्कृतविभागेन प्रभातसङ्गीतस्य साहित्यिकं साङ्गीतिकं मूल्यं च एतं विषयम् अनुसृत्य राष्ट्रीयचर्चासत्रमेकं मुम्बई विद्यापीठस्य सङ्गीतविभागेन सह ऑगस्ट मासे आयोजितम्। मुम्बई विद्यापीठस्य संस्कृतविभागः योग सिद्धान्तः तथा च अभ्यासः योग थियरी एण्ड् प्राक्टिस् इति विषयस्य उपरि अन्ताराष्ट्रीयचर्चासत्रम् आयोजितवान्। कविकुलगुरु कालिदास संस्कृतविद्यापीठस्य पूर्वकुलगुरोः मधुसूदन पेन्ना महोदयस्य उद्घाटनभाषणेन चर्चासत्रस्य प्रारम्भः जातः। गणेशराव महाभागेन बीजभाषणं प्रस्तुतं। डॉक्टर मिकी मेहता विशेषातिरूपेण चर्चासत्रस्य उद्घाटनसत्रे उक्तवान्। क्रिस्तोफर न्यूपोर्ट विद्यापीठतः ग्राहम श्वाइग महोदयः एतस्मिन् चर्चासत्रे योगसूत्रम् अनुसृत्य विशेषव्याख्यानं दत्तवान्। संस्कृतविभागस्य भूतपूर्व विभागप्रमुखा तथा च कविकुलगुरु कालिदास विद्यापीठस्य पूर्वकुलगुरोः डॉक्टर उमावैद्य महोदयायाः भाषणेन चर्चासत्रस्य समापनकार्यक्रमः सञ्जातः। स्थलाभ्यास अन्तर्गतः छात्रेभ्यः अहमदाबाद पर्यटनस्य आयोजनम् अस्माभिः कृतम्। तत्र गत्वा अहमदाबाद, लोथल, मोढेरा, अडलज की वाव, साबरमती एतेषां स्थलानां प्राचीनकलास्थापत्यदृष्ट्या अवलोकनं विद्यार्थिभिः कृतम्। तथा च LD इन्स्टिट्यूट् कोबा ग्रन्थालययोः हस्तलिखितानां संरक्षणविषये ज्ञानम् अधिगृहीतम्। विभागे हस्तलिखितशास्त्रविषये पदविका अभ्यासक्रमः प्रचलति। हस्तलिखितशास्त्रस्य छात्राः नासिकनगरम् अभ्यासपर्यटनार्थं गतवन्तः। तत्र गत्वा जयन्तगायधनी महोदयस्य हस्तलिखितसङ्ग्रहं सर्वे दृष्टवन्तः। तदनन्तरं सर्वैः प्राचीनमन्दिराणाम् ऐतिहासिकस्थलानां च दर्शनं कृतम्।
हर्षं जायते मे मनसि उद्घोषयितुं यत् संस्कृतविभागेन षष्ट्यब्दिपूर्तिम् अनुलक्ष्य नूतनाः अभ्यासक्रमाः पदव्युत्तरपदविका अभ्यासक्रमाः साधिताः तेषां प्रवेशप्रक्रिया अपि सञ्जाता। भगवद्गीतायां पदविका तथा च योगशास्त्रम् अर्थशास्त्रम् आर्षमहाकाव्यपुराणम् अभिजातसंस्कृतसाहित्यम् इत्यादिषु विषयेषु पदव्युत्तर अभ्यासक्रमाः एतस्मात् वर्षात् प्रारब्धाः। छात्राणाम् अपि अनुत्तमः प्रतिसादः लब्धः। I am happy to tell you that we have almost 500 students of diverse age groups ranging from 21 to 80 and that too from various disciplines. षष्ट्यब्दिपूर्ति हिरकमहोत्सवम् अनुलक्ष्य श्रावणपौर्णिमायाः नाम विश्वसंस्कृतदिनस्य औचित्यं साधयित्वा भारतीयज्ञानपरम्परा इति विषयम् अधिकृत्य 60 व्याख्यानानां मालिका संस्कृतविभागेन यूट्यूब माध्यमेन प्रचालिता। व्याख्यानमालायां डॉक्टर गौरी माहुलीकर, डॉक्टर विजय पंड्या, डॉक्टर सिद्धार्थ वाकणकर, डॉक्टर वीणा लोंढे, डॉक्टर जयश्री साठे, डॉक्टर अभिजित दांडेकर एतैः तथा च विभागस्य प्राध्यापकैः संशोधनछात्रैः तथा च अन्यैः विद्वज्जनैः एतास्यां व्याख्यानमालायां भारतीयज्ञानपरम्पराविषये अवबोधनं कृतम्। इतिहासः, तत्त्वज्ञानम्, आयुर्वेदः, हस्तलिखितशास्त्रं, संशोधनशास्त्रं, मूर्तिशास्त्रं, नाट्यशास्त्रं, ग्रन्थलेखनशास्त्रम्, उच्चारणशास्त्रं, काव्यशास्त्रं, खगोलशास्त्रं, कृषिशास्त्रं, वनस्पतिशास्त्रं, वास्तुशास्त्रं, गणितशास्त्रं, जलशास्त्रं, पशुशास्त्रं, चित्रसूत्रं, रत्नशास्त्रं, धातुशास्त्रं, कोशशास्त्रम् इत्यादीन् विषयान् अनुसृत्य व्याख्यानानि तज्ञैः गुम्फितानि। नूतनशिक्षानीत्यां संस्कृतभाषा तथा च भारतीयज्ञानपरम्परा विशेषरूपेण उल्लिखिते। संस्कृतविभागस्य दायित्वं प्रमुखरूपेण वर्तते संस्कृतभाषायां विद्यमानानां ज्ञानराशेः प्रकटनं सर्वविद्याशाखिनां कृते करणीयम्। एवमेव उद्देशः आसीत् 60 व्याख्यानानां मालिकायाः। मुम्बै विद्यापीठस्य संस्कृतविभागेन षष्ट्यब्दिपूर्तिमनुलक्ष्य प्रकाशनानि अपि कृतानि। मिथ्स् ऑफ क्रिएशन, भक्ति इन वैष्णव ट्रेडिशन्स् तथा च द्रुमविचित्रीकरणं, छायानिर्झरणी एतानि प्रकाशनानि सन्ति। हिरकमहोत्सवम् अनुलक्ष्य aspects of Indo-Iranian traditions तथा च dimensions of Prakrit studies अपि प्रकाशिते भविष्यतः। We are also publishing the souvenir, that is Smarana Ranjani, which will be a collection of memories composed by all our former professors, visiting faculties, students and alumni. रामायण तथा च रामायण परंपरा महाराष्ट्रे संस्कृताध्ययनम् एते द्वे चर्चासत्रे हिरकमहोत्सवेऽस्मिन् आयोजिते। रामायणस्य चर्चासत्रे सर्वैः विभागस्य पूर्वप्राध्यापकैः शोधनिबन्धानां प्रस्तुतीकरणं कृतम्। रामायणस्य समृद्धपरम्परायाः चिन्तनं समीक्षा जाता तथा च रामायणस्य अपरिचितपाठ्यावृत्तीनाम् अपि उल्लेखः अभवत्। गुजरात विद्यापीठस्य ज्येष्ठः संस्कृतप्राध्यापकः तथा च अस्माकं मुम्बै विद्यापीठस्य संस्कृतविभागस्य ज्येष्ठः छात्रः माननीय डॉक्टर विजय पंड्या महोदयः बीजभाषणम् अकरोत्। महाराष्ट्रे संस्कृताध्ययनम् एतम् अनुसृत्य चर्चासत्रम् आयोजितव्यम् एषा संकल्पना माननीयानां वरखेडी महोदयानाम् आसीत्। संस्कृताध्ययने महाराष्ट्रस्य योगदानं किम् एतत्तु चिन्तनीयमेव, अपि तु भविष्यत्कालस्य दिशा अपि निर्धारणीया। एषः विचारः चर्चासत्र आयोजनस्य आसीत्। महाराष्ट्रस्य विविधः संशोधकाः प्राध्यापकाश्च संस्कृताध्ययनविषयकान् विचारान् प्रस्तुतवन्तः। षष्ट्यब्दिपूर्तिः नाम विभागस्य कृते चिन्तनस्य कालः। एतेषु वर्षेषु विभागस्य विकासस्य विविधाः अवस्थाः दर्शनीयाः तथा भविष्यत्काले किं करणीयं तस्य अपि निर्धारणम् आवश्यकम्। अतः अस्माभिः नूतन उपक्रमाणाम् आरम्भः कृतः अस्ति तथा च कानिचन नूतन उपक्रमाणां सङ्कल्पः अपि करणीयः। संस्कृत परिचय ऑनलाइन अभ्यासक्रमः, नेटसेट कार्यशाला, भारतीय ज्ञान परंपरा आधारित विद्यार्थीनां कृते चर्चासत्रं, संस्कृतं तथा च चरितार्थ मार्गाः, संस्कृत एंड करियर अपॉर्चुनिटीज तथा च आदिशंकराचार्य अध्यासनम् अद्वैताध्ययनस्य कृते
तथा च पाणिनि अध्यासनं व्याकरणं तथा संगणकीय भाषाविज्ञानस्य कृते संस्थापनीये इति कार्याणि विस्तारितहीरकमहोत्सवे नियोजितानि सन्ति, संकल्पितानि सन्ति। अस्माकम् आदरणीयानां कुलगुरूणां प्रेरणया तथा च मार्गदर्शनेन विना एतेषां साफल्यं नैव शक्यम्। वयं यम् अग्रिमं मार्गम् अनुसरामः तेन संस्कृतविभागस्य निरन्तरां वृद्धिं समृद्धिं च आकाङ्क्षामहे। स मार्गः ज्ञानप्रेरणया तथा च संस्कृतभाषायाः साहित्यस्य अनुरागेण च विकीर्णः भवेत् इति वयम् आशास्महे। पुनरेकवारं सर्वेभ्यः हार्दं स्वागतं। नमो नमः। धन्यवादाः डॉक्टर गावडे महोदया। अधुना माननीय कुलगुरूणां वर्खेडी महोदयानां परिचयं दातुम् अहं विभागस्य सहयोगी प्राध्यापिकां डॉक्टर माधवी नरसाय महोदयां प्रार्थये। भूयांसि नमांसि। विबुधवरेण्यान् केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलगुरून् सन्माननीयान् डॉक्टर श्रीनिवास वर्खेडी महाभागान् परिचयं कर्तुम् अतीव मोमुद्यते मे चेतः। महोदयैः तत्पूर्वं कर्नाटक संस्कृत विश्वविद्यालयस्य कुलगुरुपदं, तदनन्तरं कविकुलगुरु कालिदास विश्वविद्यालयस्य तथैव गोण्ड्वाना विश्वविद्यालयस्य कुलगुरुपदम् अलङ्कृतम्। एतैः विश्वविद्यालयैः न्याक् मध्ये प्रभावशालिन्यानि मानाङ्कनानि प्राप्तानि। अत्र भवद्भिः शिक्षामन्त्रालयस्य तथैव विद्यापीठ अनुदान आयोगस्य महत्वपूर्णानि पदानि ललामभूतानि। महामहिम राष्ट्रपति महोदयैः महर्षि बादरायण पुरस्कारेण सन्मानितः अत्र भवन्तः। महोदयानां नेचुरल लैंग्वेज प्रोसेसिंग that is NLP, संस्कृत कॉम्प्यूटेशनल लिंग्विस्टिक्स, भारतीय दर्शनं, संस्कृत साहित्यम् इति एतेषु विषयेषु पाटवं तथैव विशिष्टं प्रावीण्यं च अस्ति। संस्कृत नेट रामायण रिसर्च NLP संबंधितानाम् अभ्यासक्रमाणां रचनम्, आन्तरशाखीय संशोधनं, क्रेडिट बेस्ड ग्रेडिंग सिस्टम NEP, मणिपाल संस्थानां महाभारतम् अधिकृत्य संशोधनम्, एतेषु विषयेषु अत्र भवद्भिः भूरि योगदानं कृतम्। पूर्णप्रज्ञ विद्यापीठे गुरुकुलमाध्यमेन 17 वर्षपर्यन्तं वेदान्तस्य अध्ययनं महाभागैः कृतम्। अत्र भवतां ग्रन्थैः ऑक्सफोर्ड यूनिवर्सिटी तथैव हार्वर्ड विश्वविद्यालयस्य ग्रन्थागाराणि सुशोभितानि। कनाडा, अमेरिका, फ्रांस, बेल्जियम, श्रीलंका, थाईलैंड इत्यादि देशेषु व्याख्यानार्थम् अत्र भवद्भिः प्रवासः कृतः। अन्ताराष्ट्रीय योग दिवसे अत्र भवतां महत्वपूर्णं योगदानम्। नेतृत्वगुणोपेतैः महाभागैः ऑल इंडिया ओरिएंटल कॉन्फरेंस अस्य सम्मेलनस्य शतकमहोत्सवः आयोजितः। एतादृशाः विद्वांसः, नेताराः, प्रशासकाः कार्यबाहुल्यम् अविगणय्य अस्मान् प्रशंसितुं समुपस्थिताः धन्याः खलु वयम्। एवम् अत्र भवतां स्वागतं व्याहृत्य विरमामि अतिविस्तरात्। धन्यवादाः। Thank you, madam. I request Dr. Shakuntala Gavde madam to welcome our chief guest once again in our program after his introduction.
एषः अस्माकं कृते अतीव मोदस्य विषयः यत् संस्कृतविभागेन हीरकमहोत्सवं मनसि अवधार्य 4 पुस्तकानि अस्मिन् वर्षे प्रकाशितानि। तेषां विमोचनार्थम् अहं सर्वान् माननीयान् प्रार्थये। प्रथमं पुस्तकमस्ति मिथ्स् ऑफ क्रिएशन। Myths of Creation is a revised and enlarged edition of the book with the same title published on the occasion of the Silver Jubilee year of the Department of Sanskrit, University of Mumbai. The book carries accounts of creation across various cultures around the globe. This book contains the Vedic accounts and takes into consideration the Upanishads, epics and Puranas, Jain Buddhist narratives. This book is edited by Shakuntala Gavde and Dr. Madhavi Narsaye. द्वितीयं पुस्तकम् अस्ति छाया निर्झरिणी। Chaya Nirzirini is a noteworthy anthology that compiles literary works translated into Sanskrit from various languages such as English, Marathi, Gujarati, and more. The anthology showcases a diverse range of poetic forms, including metrical, lyrical, and freehand styles. This book is also edited by Dr. Shakuntala Gavde. तृतीयं पुस्तकम् अस्ति भक्ति in Vaishnava traditions. The book Bhakti in Vaishnava tradition explores various dimensions of bhakti in Vaishnavism. चतुर्थं पुस्तकम् अस्ति द्रुम विचित्रीकरणम्। अस्य लेखिका अस्ति नित्या रंगनाथन महोदया। भवती कृपया व्यासपीठम् आगमनं करोतु इति प्रार्थना। The book Druma Vichitrikaranam is born out of the curiosity to understand the extent of knowledge which ancient Indians had about the plant systems. This book is edited by Dr. Shakuntala Gavde. Myths of Creation and Bhakti in Vaishnava traditions are available for purchase on the bookstall near the registration desk. हिरकवर्ष निमित्तेन स्मरणिका प्रकाशनं कर्तव्यम् इति विभागेन मनसि निर्धारितम्। स्मरणरञ्जनी इति स्मरणिकायाः सार्थं नामधेयम्। स्मरणिकायाः कार्यं विभागे प्रगतिपथि वर्तते। अस्मिन् कार्यक्रमे एतस्याः स्मरणिकायाः मुखपृष्ठस्य उद्घाटनम् अधुना भवति। सर्वेभ्यः धन्यवादान् व्याहरामि। माननीयः डॉक्टर विजय पंड्या महोदयः अस्माकं विभागं ग्रन्थान् उपहाररूपेण दातुम् इच्छति।
तान् स्वीकर्तुम् अहं डॉक्टर शकुन्तला महोदयां प्रार्थये। कृपया महोदयः व्यासपीठम् आगच्छेत्। In all humility, I present these 3 volumes of the Valmiki Ramayana, typical edition. Other kandas are in the pipeline. They will come across in due course. Thank you very much. वाल्मिकी रामायण समीक्षित आवृत्ती बालकांड, अयोध्याकांड, सुंदरकांड। थैंक यू वेरी मच सर। अस्माकम् आदरणीयाः भूतपूर्वाः प्राध्यापकाः विभागस्य कृते आदरणीयाः गौरवास्पदाः च अस्मत्कृते ते हिरकवत् एव खलु। अस्मिन् वर्षे तेषां सर्वेषां सत्कारः करणीयः इति अस्माकं मनीषा। अद्य कार्यक्रमे माननीयानां भूतपूर्वप्राध्यापकानां सभाजनम् आयोजितम् अस्ति। I must rather address them as अभूतपूर्व प्राध्यापक instead of भूतपूर्व। एतेषां सर्वेषां गौरवं कर्तुम् अहं डॉक्टर वर्खेडी महोदयान् प्रार्थये। डॉक्टर सिंधु डांगे मैडम, she is the former head and R.G. Bhandarkar professor. She is one of the pioneers of postgraduate diploma course in mythology, which is the unique course of our department. She is not present today. Dr. Siddharth Wakankar sir. He is the leading scholar in manuscriptology and retired Deputy Director of Maharaja Sayajirao University, Vadodara. Dr. N.N. Joshi sir, he is the retired Vice Principal and Head of the Department of Sanskrit, K.J. Somaiya College. Dr. Neela Korde madam, she is the former head Department of Sanskrit, Ram Niranjan Jhunjhunwala College, Mumbai. She is not present. Dr. Vijay Pandya sir, he is the former professor, Gujarat University, Ahmedabad.
Dr. Urmi Shah madam. She is the professor of Sanskrit at St. Xavier's College, Ahmedabad. Dr. Alka Bakre madam, former head and R.G. Bhandarkar professor of the Department of Sanskrit. She is there? No. Dr. Parinita Deshpande madam. Parinita Deshpande madam is the former assistant director of KJ Somaiya Center for Buddhist Studies and former director of Mahamohopadhyay P.V. Kane Institute of Indological Studies of Asiatic Society of Mumbai. Dr. Manjusha Gokhale madam. Dr. Manjusha Gokhale madam. She is the former head of Department of Sanskrit, Ram Narayan Ruiya College, and now she is engaged as a Dean of Sanskrit faculty at Tiak Maharashtra University, Pune. Dr. Gauri Mahulikar madam. Dr. Gauri Mahulikar madam. She is the former head and professor of the Department of Sanskrit, and now she is the academic director of Chinmay International Foundation, Kerala. Dr. Uma Vaidya madam. She is the former head and R.G. Bhandarkar professor of the Department of Sanskrit and the former honorable vice chancellor of Kavi Kulaguru Kalidas Sanskrit University, Nagpur, and the member of UGC. She is not present. Dr. Veena Londe madam. Dr. Veena Londe madam. She is the retired vice principal of Nalanda Nritya Kala Mahavidyalay, Mumbai, and former Professor S.A. Dange Chair for Indology, Department of Sanskrit, University of Mumbai. Dr. Kala Acharya. Dr. Kala Acharya madam. She is the retired director of KJ Somaiya Bharatiya Sanskriti Pitham and director Sanskriti Samvardhan and Samshodhan Pratishthan. Dr. Lalita Namjoshi. She is Dr. Kala Acharya madam. She is now Professor Emeritus at KJ Somaiya Center for Dharma Studies. Dr. Lalita Namjoshi madam.
She is the Assistant Director and Principal of KJ Somaiya Bharatiya Sanskriti Peetham. Dr. Girish Jani sir. Dr. Sandhya Parvate. Dr. Sandhya Parvate. She is the retired head Department of Sanskrit, Patkar College, Mumbai. एकम आभाणकम वृथाकृत भवद्भिः सर्वैः तुलसी बाप के गाँव में रखियो न मान की आस। मैं यहाँ का छात्र हूँ और यहाँ सम्मान हो रहा है। एक बहुत बड़ा आह्वान का आप लोगों ने वृथा कर दिया। बहुत बड़ी बात है। Dr. Asavari Bapat. She worked as a teaching assistant in the Department of Sanskrit. She is an independent research scholar. She is currently working as a first secretary and director at Swami Vivekananda Cultural Center, Embassy of India, Kathmandu, Nepal. She is also not present. Mrs. Shobha Sahasrabuddhe. She has worked as an assistant professor in the capacity of ad hoc faculty in the Department of Sanskrit from 2015 to 2023. Mrs. Harshada Savarkar. She has also worked as an assistant professor in the capacity of ad hoc faculty in the Department of Sanskrit, University of Mumbai. All these professors are the alumni of the department and they are still very much attached to the department on emotional, physical and intellectual levels. The next is Dr. Mrunalini Nevaikar Gosavi. She is the alumni of the department and we are felicitating Dr. Mrunalini for her painstaking work. She worked hard to frame the NEP 2020 syllabus of MA Sanskrit. Mr. Ankush Bane. Mr. Ankush Bane is the retired staff of the department. He served the department as a senior clerk till 2015. Pandit Prabhakar Bhatkhande sir. Pandit Prabhakar Bhatkhande sir.
It is our great pleasure to felicitate Pandit Prabhakar Bhatkhande sir for his valuable contribution in the field of Sanskrit. The dramas written by sir have been celebrated and have won several prizes. He has worked and is still working actively at the age of 84 to spread Sanskrit language and to inculcate interest in this language in the hearts of many individuals. सर्वेभ्यो धन्यवादाः। वयं सर्वे डॉक्टर वर्खेडी महोदयानां विचारान् श्रोतुम् उत्सुकाः। तर्हि अहम् अस्मान् मान्यान् प्रमुखातिथीन् उद्बोधनपरभाषणार्थं प्रार्थये। डॉक्टर वर्खेडी महोदयः। भवति यदनुभावात् एडमूकोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। उत्सवप्रिया हि भारतीयाः। लाघवमेव पुत्रोत्सवं मन्यन्ते वैयाकरणाः। लाघवे खलु उत्सवः, गौरवेपि उत्सवः। अधुना गौरवं दत्त्वा उत्सवः कृतः, अधुना भाषणलाघवेन उत्सवं कारयामि। महाराष्ट्र राज्यस्य पंक्तिपावनाः सर्वेऽपि आचार्याः अत्र उपस्थिताः। मुम्बै विद्यापीठस्य संस्कृतविभागस्य हीरकमहोत्सवप्रसङ्गे भागं ग्रहीतुं मादृशस्यापि कश्चन भाग्योदयाद् अवसरः प्राप्तः इति आत्मनः धन्यतां मन्ये। यथात्र सभ्याः मुदिताः तथैव अहं परममुदितोऽस्मि। तदर्थं मम आह्वानाय कृतप्रयासं संस्कृतविभागं विशिष्य विभागस्य तिस्रः वेण्यः एव उपस्थिताः। वेणी
बन्धः अत्र जातः। आचार्याः शकुन्तला, माधवी एवं सुचित्रा महाभागाः समुपस्थिताश्च पूज्याः श्रद्धेयाश्च प्राचीन आधुनिकयोः परम्परयोः निर्वाहकाः आचार्याः कस्य नाम गृह्णामि कस्य न गृह्णामि। अत्र वेदीं मण्डयितुम् अर्हाः सर्वे सभां मण्डयन्ति। सभाम् उपविष्टारः वेदीं मण्डयन्ति संख्याभेदकारणतः। यदि संख्याभेदः स्यात् सर्वे भवन्तः अत्र उपविशेयुः, वयं तत्र उपविशेम। अस्तु, एनामेव वेदीं मत्वा नमस्करोमि। हीरकमहोत्सव प्रसंगे डॉक्टर शकुन्तला महोदया कस्मिंश्चित् दिने मां दूरवाण्या अबोधयत्। एवं कश्चन प्रसङ्गः अस्माकं विश्वविद्यालयस्य संस्कृतविभागे वर्तते। बहुभ्यः छात्रकालादपि अहं मुम्बै विश्वविद्यालयस्य संस्कृत पुणे मुम्बै नगरयोः महदस्ति गौरवम् आभारतं। काचित् प्रतिष्ठा अस्य संस्थानस्य वर्तते। तेन कारणेन सर्वेषामपि अत्र काचित् दृष्टिः भवत्येव। तेन कारणेन अहम् अत्यन्तमेव मुदितः सञ्जातः। मुम्बै संस्कृतविभागस्य हीरकमहोत्सव प्रसङ्गे भवन्तः सर्वे विद्वांसः द्रष्टव्याः इति हेतोः एतस्मिन् कार्यक्रमे अहम् उपस्थितो भविष्यामि। अत्र सर्वेप्याचार्याः महाराष्ट्रस्य आचार्याः अवश्यम् आह्वातव्याः इत्येवं रूपेण तां निवेदयम्। तदनु एषः प्रसङ्गः तया रचितः। तदर्थम् अहं तस्यै अवश्यं कार्तज्ञं निवेदयामि। अत्र यद्यपि मम विश्वविद्यालयस्य महान् कश्चन कार्यक्रमः देहल्याम् आयोजितः, यत्र राष्ट्रपतिमहाभागः आगमिष्यति, तेन कारणेन व्यस्ततायां सत्यामपि अत्र मनः स्थापयित्वा तत्र स्थातुम् अशक्तः। अत एव अत्रैव आगतः। अत्र आगत्य तत्र मनः न स्थापितवान्, अत्रैव अस्मि। एवं भवतां सर्वेषां व्याख्यानानि श्रुतानि, अपूर्वाणि। इतिहासः श्रुतः, श्रीकान्त पहोलेकर महाभागानाम् इतिहासः, एवं जोशी महाभागानाम्, एवं रूपेण महाराष्ट्रस्य या परम्परा अद्य वस्तुतः सत्रद्वये केवलं झलक् दर्शितं। तत्र किमपि परिपूर्णता तु मनसि नागता। परन्तु यथा व्यङ्ग्यचित्रप्रसङ्गे काश्चन रेखाः रच्यन्ते, ताभिः रेखाभिः सम्पूर्णं मुखम् अनुमीयते। एवं महाराष्ट्रस्य यत् पाण्डिती परम्परायाः, आधुनिकविमर्शपरम्परायाश्च रेखाद्वयं रेखात्रयं रचितं, तेन सर्वम् अनुमितं। व्यञ्जनायां खलु आनन्दः, ध्वनौ आनन्दः, न तु समग्रे चित्रे रचिते कोऽयम् आनन्दः। अत्र सत्रद्वये मया भागः गृहीतः। श्रोतव्यं श्रुतं। भवतां मुखतः यत् श्रुतं तस्यैव तेनैव मुखरितोऽस्मि। किञ्चिदस्मि अत्र द्वित्राणि मदीयान् द्वित्रान् आशयान् उपस्थाप्य विरमामि। यद्यपि परिवर्तिते काले अस्माभिः किं करणीयमिति चिन्तनीयं वर्तते। When a person attains 60 years, he thinks to retire. रिटायरमेंट का एज हो गया, क्योंकि the body does not grow.
slowly it diminishes, it goes down. अतः पुरुषस्य 60 वयसि प्राप्ते निवृत्तिं गच्छति, परन्तु संस्थायाः 60 वर्षाणि भवन्ति चेत् हीरकमहोत्सवः आचर्यते। किमर्थम् इत्युक्ते यद्यपि अत्र प्राचीनाः सर्वे सम्मानिताः आचार्याः, परम्परा अस्ति इयं, प्राचीनपरम्परा स्मृता, प्रत्यक्षाश्च अत्र आनीताः, ते साक्षात्कृताः अस्माभिः, उनको सम्मान भी किया गया। तो उसी परंपरा के परंपरा रुकती नहीं है, तो आने वाली श्रृंखला भी यहां उपस्थित है, तो आने वाली श्रृंखला भी उपस्थित है, ये भी इंपॉर्टेंट है। तो वर्तमान श्रृंखलापि अस्ति, भविष्यत् श्रृंखलापि अत्र लक्षिते। एवं जैसे एक मृत या भवति पाकेन अंगारं भवति, तदेव अंगारं कालेन हीरकं भवति। मुंबई विभागः अद्य हीरकं जातः। जब हीरकं भवति चेत् तत् वज्रं भवति, तस्य मूल्यमपि वर्धते, तत् अत्यन्तं कठोरमपि भवति, दृढं भवति, कोऽपि तद् नाशयितुं न शक्नोति, तद् दृढीकृतं भवति। यश्च मृति संस्कारः स संस्कारः अंगारे पुनः दृढीकृतः। वर्णपरिवर्तनं जातं हीरके, जाज्वल्यमानं भवति। यदा च हीरकं भवति तदानीं तस्य रक्षापि अधिकं करणीया। मृदः रक्षार्थं परिश्रमो नास्ति, हीरकस्य रक्षायै परिश्रमः अधिकः करणीयः। अयं हीरककालः, अतः उत्सवोप्यस्ति, आत्मकर्तव्यबोधोप्यस्ति। जब संस्कृत भवनं किंचित् अत्र निर्मितम् इति मया यदा श्रुतम् आचार्य गौरी मोहलिकर् महाभागायाः तत् अन्येषाञ्च अत्र सहयोगेन, मुम्बै सदृशे विद्यापीठे यदि संस्कृतस्य किञ्चित् स्थानं भवनरूपेण अस्ति, भवनचिह्नितं किञ्चित् स्थानम् अस्ति, भवनानि न भवन्ति संस्थाः, परंतु भवनम अपेक्षितम्। जो मुंबई में आता है वो यदि घर नहीं करता है तो वो लौट जाता है। मुंबई में वृत्ति के लिए आता है लेकिन घर नहीं है तो लौट जाता है, यदि घर बनाता है तो यही रह जाता है। तो संस्कृतं मुंबई विद्यापीठे स्वीय भवनेन तस्थिरं जातं, परन्तु भवनमेव न भवति संस्था, व्यक्तयः संस्थाः भवन्ति। अत्र व्यक्तयः अपि तस्य परम्परायाः दायित्वनिर्वाहकाः व्यक्तयः बहु मुख्याः भवन्ति। दायित्वबोधस्यापि अयम् अवसरः। इतिहासस्य स्मरणं कर्तव्यं। पास्ट, हमारी पुरानी कहानी क्या है, परंतु तत्र तेन अस्माकं मनसि पास्ट इज टू किं जातं भारते इति एकं जानी सर, ये प्रॉब्लम हो गया है, वी आर इन ट्रबल बिकॉज वी ऑलवेज सेलिब्रेट द पास्ट। वी शुड नॉट सेलिब्रेट द पास्ट, वी शुड रिकॉल द पास्ट, वी शुड एक्नॉलेज द पास्ट, बट वी शुड सेलिब्रेट द प्रेजेंट। वी शुड सेलिब्रेट द प्रेजेंट। कितने दिन हम पुरानी वैभव को हम सेलिब्रेट करते रहेंगे? सेलिब्रेट नहीं करने के लिए, वो तो एक्नॉलेज करने के लिए। वी शुड एक्नॉलेज इट, वी शुड रिकॉल इट, वी शुड रिमेंबर एंड बी कॉन्फिडेंट अबाउट इट बिकॉज इट डेवलप्स कॉन्फिडेंस इन अस। यस, our tradition is such, we can do this. And those days of struggle have gone. I tell you, the struggle that you have seen, I am not seeing those struggles. यथा उच्यते खलु कालिदासेन सूत्रे किमुच्यते तदुच्यते मणौ वज्रसमुत्कीर्णे सूत्रे सूत्रस्य वास्ति मे गतिः। मणौ वज्रसमुत्कीर्णे सूत्रस्य वास्ति मे गतिः।
today's Sanskrit work is really not hard work, because today's faculty members are really enjoying, because those hard days have gone. The easy system has been created here. Yes, there are hardships, not for Sanskrit. There are hardships for the universities. If hardships are seen, those hardships are for the entire system. So you should not say that we are struggling. No, you are not struggling. So Sanskritasya chitram parivartitam jatam. Because I am telling this with so much confidence. Atra bahavaha bahu rajyani na atitavantah iti manya. So my service is, throughout my service I just traveled one place to another place, and I have seen the scenario of Sanskrit studies in entire India, not only one place, and tradition, modern, non-tradition, whatnot. So I am fortunate to look into the system in depth, studies at core, then how people are creating new avenues in private system, in public system. So what I am placing before you is, we are not in hardships. With the advancement of technologies, with the acceptance of new education policy, with the publicity and acceptance of the society, it has gone, and people are really looking at their roots, and roots are in Sanskrit. People have identified it, and we are in better situation. Yes, what is the perception that we have created about Sanskrit? That we need to look at. Adya Samskrita Vishaye Kidrisham Drishyam Jananam Manasi Vartate. Kidrishi Parikalpana Asti. What is Sanskrit for them? Be it in public, be it in the minds of young people. Tarunanam Manasi Kim Asti. But many a times people ask the similar questions to everyone. Mam prachyante cheta ham kathayami samskrite vritti kaushalani atho vritti avasaraha ke santi iti janaha prachanti. You know, this question cannot be answered so easily. I don't discuss this today, but that is not the only way to look at Sanskrit. Samskritasya nanamukhani santi, nana ayamaha santi. Teshu ayameshu asmakam pashantu yathayatham bharate ayurvedasya yoga vijnanasya cha athva अनुबंधी विषयाणाम प्रचारः जातः वैश्विक स्तरे प्रचारः जातः दर्शनानां योग दर्शनस्य एवं वैश्विक स्तरे केषाञ्चन विषयाणां संस्कृत मूलानां विषयाणां प्रचारो जातः पर तस्य लाभः कस्य जातः संस्कृतस्य न जातः यू कैन सी दैट द अर्थकर्यः विद्याः संस्कृते सन्ति इति सर्वे अवगच्छन्ति ताभिर्विद्याभिः अर्थमर्यादापि निर्मिता अर्थसंसारः निर्मितः अर्थप्रपञ्चः निर्मितः द बिजनेस ऑफ योगा in millions, and the root of that vidya people are doubting. So Ayurvedasya idanim post corona situation, we know all those things. Evam भारतस्य याः अर्थकर्यः विद्याः सन्ति तासां विषये यदि आदरः अस्ति संस्कृते तस्य मूलबन्धनं केन करणीयं संस्कृतेन सह बन्धनं केन करणीयं वी शुड डू इट I am happy for the activities of the department. We should not be confined to Department of Sanskrit is only offering one program, that is Sanskrit. That was the necessity of the day. But today, the necessity has changed. Aspirations have changed. I am happy that department is now offering multi-dimensional programs so that the recognition of Sanskrit department becomes in different way. So they look at the department from different perspectives, and so that
ultimately department, it is not the growth of the department, it is the growth of Sanskrit fraternity. So I congratulate the faculty members of the department and students for taking such initiatives. अत्र किंचित अहम चित्रान् अंशान् भवतां पुरस्ताद् उपस्थापयितुम् इच्छामि. How do we place Sanskrit in modern context? Today, Sanskrit means in nowadays in the terms of NEP terms, Sanskrit means IKS. So IKS लोगों को समझने लगे. संस्कृत को एक भाषा के रूप में पहले समझते थे. ये भाषा है. एक ऐसा डिस्कशन होता था संस्कृत को अलग अन्य भाषाओं के साथ भी वो डिस्कस करते थे. प्रॉब्लम हमारा था. सी व्हेन द लैंग्वेज लर्निंग की बात आती है तो व्हाई शुड वी फाइट विद द रेस्ट ऑफ द लैंग्वेजेस? यदि मराठी पढ़नी है तो पढ़नी है, और हिंदी पढ़ना है तो पढ़ना है, और all these languages, as long as they live, संस्कृत lives. तो संस्कृत किसी भाषा से स्पर्धा नहीं करती है. क्या माता अपने बेटियों से स्पर्धा करती है? नहीं करती. क्यों करती है? करना भी नहीं चाहिए. संस्कृत को एक अलग ढंग से भारतीय भाषा परिवार, जो आज हम सोचते हैं भारतीय भाषा परिवार का एक अंग मात्र नहीं है. भारतीय भाषा परिवार का एक परिवार करने के लिए, देखिए, जब घर में बड़ी माँ होती है, दादी माँ, सो दादी माँ के कारण परिवार बनता है. जब दादी माँ चली गई तो परिवार बिखर जाता है. तो जब तक दादी माँ है तो परिवार को अखंड बना के रखती है. ये रिलेशन है. तो इस तरह का रिलेशन संस्कृत से बना है. कौन मना कर रहा है? कोई मना नहीं कर रहा है. तो इसलिए संस्कृत को यदि ये करना है तो अन्य भारतीय भाषाओं का प्रचार प्रसार और निष्ठा होनी चाहिए. यदि सभी भारतीय भाषाएं जीवित है तो संस्कृत अवश्य जीवित है. संस्कृत का कोई अलग संस्थान नहीं चाहिए. और संस्कृत यदि ऐसे हम सोचेंगे तो संस्कृत के बारे में अलग से स्थान हमें उनके साथ देने के लिए नहीं है. अलग से स्थान संस्कृत के लिए है ऑलरेडी. तो उसको एक हमारा चित्रण क्या था? संस्कृत प्राचीन भाषा है, संस्कृत पुरातनी भाषा है, संस्कृत एक क्लासिकल लैंग्वेज, मृत भाषा है. क्लासिकल लैंग्वेज बोलते ही मृत भाषा हो जाएगी. Don't tell hereafter, don't tell Sanskrit is a classical language like Greek and Latin. No, that we need to eradicate. Sanskrit is not a class. Writing शुरू करेंगे हम. Sanskrit is not a classical language like Greek and Latin. Okay, because Greek and Latin have dead. They are living in the books. संस्कृतं तथा नास्ति. संस्कृतं वक्तुं, संस्कृतं श्रोतुं, संस्कृते कवयितुं, संस्कृते नटयितुं जनाः, नाटयितुं च जनाः सन्ति. अतः संस्कृतं न मर्यादितं, संस्कृतं ग्रंथालय मर्यादितं नास्ति. अतः संस्कृतस्य भाषामात्र जीवनं नास्ति. संस्कृतस्य केवलं क्लासिकल लैंग्वेज, शास्त्रीय भाषा तो अस्ति, परंतु क्लासिकल लैंग्वेज नास्ति. एंड संस्कृतम is not a language like any other languages. So tasmat we need not fight with the rest. संस्कृतस्य एकं ज्ञानस्वरूपं किंचित् अस्ति. IKS इति नाम्ना उच्यते. परन्तु तस्य इदानीं प्रकाशः आगतः. तस्मिन् प्रसंगे तस्य लाभः अस्माभिः स्वीकर्तव्यः. परन्तु यदि न स्वीक्रियते चेत् अन्ये स्वीकुर्वन्ति. तत्र डिस्टॉर्टेड रूपमपि कदाचित् आगच्छेत्. I am happy that department has taken some initiatives to promote IKS through Sanskrit. 60 lecture series have been 60 lectures are arranged through YouTube. So I am happy. I will definitely listen to those lectures and I will try my best to look at them. Another problem of Sanskrit is don't misunderstand me. संस्कृतस्य पाली प्राकृतयोश्च विभागः कृतः. प्राचीन काले संस्कृतं नाम न संस्कृतं.
प्राकृतमपि योजयित्वा संस्कृतं भवति। संस्कृतज्ञः कश्चित् प्राकृतमपि जानाति, प्राकृतभाषावित् संस्कृतमपि जानात्येव। संस्कृतनाटकेषु परिपूर्णानि संस्कृतमयानि नाटकानि कदापि नासन्। सर्वदैव संस्कृतभूयिष्ठानि प्राकृतप्रचुराणि वा कदाचित् प्राकृतसम्बद्धानि वा नाटकानि विरच्यन्ते स्म। एवञ्च इदानीं संस्कृतनाटकेषु प्राकृतस्वरूपं निष्कासितं। संस्कृतं तस् प्राकृतमपि संस्कृतायित्वा कारितं, संस्कृतरूपम् आचरितं, छायारूपमानीतं। तेन प्राकृतं गतं, प्राकृतविभागः पृथक् कृतः, पालिविभागः पृथक् कृतः। दट्स् अनदर् डिवैड एंड रूल एतन्मध्ये एतदपि आगतमस्ति। देयरफॉर वी शुड अगेन एम्ब्रेस संस्कृत प्राकृत पाली भाषाणां भारतमूलानां भाषाणां संगमः यथा स्यात् तथा अस्माकं प्रयासो विधेयः। टुडे आई वाज हैप्पी टू लिसन टू प्रोफेसर जानी साहब। आपने बताया ये बुद्धिस्ट एंड जैनिस्ट स्टडीज को भी संस्कृत का जो योगदान है, संस्कृत में योगदान है, उसको हमें स्मरण करना चाहिए। स्मरण मात्र नहीं, वो बहुत बड़ा योगदान परंपरा भी है। तो इसको इन सबको देखकर, क्योंकि फ्यूचरिस्टिक जब प्लान करेंगे, वी शुड हैव दिस इन आवर माइंड। एट द एंड आई वुड लाइक टू से पास्ट इज टू एक्नॉलेज, प्रेजेंट इज टू सेलिब्रेट, and don't discredit yourself. We should introspect. We should do some introspection, but that doesn't mean that we are not doing well. जनाः कथयन्ति संस्कृत विभागे छात्राणां संख्या न्यूना जाता, तद् जातम्, एवं जातं, वृत्तिः कुत। See, all those to discourage you. All those statements are to ultimately destroy your confidence. पिछले 15 साल में मैं काम कर रहा हूं, मुझे कोई कॉन्फिडेंस कम नहीं हुआ है, और मुझे कभी लगता नहीं कि हमारा खत्म होगा, नहीं होगा। हमारा घर को हम बचाएंगे, ठीक है। तो आज देखिए 15 years back, and when I was student, when I was student in a Gurukula, okay, where there was no गंध ऑफ इंग्लिश, आप सोच भी नहीं सकते हैं, ऐसे गंध भी नहीं बहता है, ठीक है। तादृश गुरुकुले अध्ययनं मया कृतं, यत्र कदापि नासीत् आङ्ग्लभाषायाः गन्धोऽपि नासीत्। परन्तु यथा यथं जनाः मां पृच्छन्ति स्म, मां न केवलं मां पृच्छन्ति स्म, परिवारान् पृच्छन्ति स्म, क्या आप पंडिताई करेंगे? हम करेंगे, जरूर करेंगे, क्यों नहीं करेंगे। द इश्यू वाज पीपल हैड डिफरेंट परसेप्शन। और ये संस्कृत परंपरा में क्या होता है, इस तरह भाव एक था। और वैसे तो मैं क्यों इसको सब्जेक्टिव विषय को आपको बता रहा हूं, तो इसलिए बता रहा हूं, सिचुएशन हैज चेंज्ड। तब व्हेन आई स्टार्टेड टीचिंग इन IITs, in my classroom 120 students with MTech, BTech, and the faculty members used to attend. Then the day I told my parents, see, today my lectures are attended by engineers and others, okay? And I told them this is going to be the scenario in entire India. आपके क्लासरूम भर जाएंगे। ऐसा नहीं होता है सिचुएशन, हमेशा ऐसा नहीं होता है। तो सी हाउ टू काउंट, तो अभी कितने भारत में जो NEP के बाद जो प्रयास चल रहे हैं, द एफर्ट्स दैट आर गोइंग ऑन इन एजुकेशन सिस्टम, all the universities, all the departments will slowly come towards Sanskrit. ऐसा नहीं कि physically आएंगे, they look towards Sanskrit. The aspirations for Sanskrit has increased. Aspirations have increased, and people are looking at us. Therefore, संस्कृत विभाग में कितने लोग हैं ये important नहीं है। संस्कृत विभाग से लोग जो है वो कितना चाहते हैं, उसको देने की क्षमता हमें बढ़ाना है। So I'm happy that, so though the department has a very hand countable
faculty members in permanent positions. Department with its alumni, with its teachers and other students, it is ready to cater the services to the rest of the world. मुंबई विद्यापीठ में ऐसा होना चाहिए. और I have seen the past of Pune. I have seen it's not just glory, and the time has changed. Same idea may not be there, but as Professor Prasad Joshi told us, today the digital age, you cannot publish the books. You have to publish on in digital platform. So that future has to be planned out. कालानुगुणे कालबाधिताः न भवेम. अतः संस्कृतस्य नूतन स्वागतं यथा अस्ति तथा be strategic. And this is the time of transformation. So we need to work. तत्र केवलम आंग्ल भाषया सीमितं न स्यात्. नक्र स्वस्थानमासाद्य गजेन्द्रमपि कर्षति. यदि स्वस्थाने यदि अस्माकं सामर्थ्यं नास्ति तर्हि कोऽपि अस्मान् न गणयति. स्वस्थाने स्वभाषायां स्वशास्त्रेषु अस्माकं दृढा गतिः स्यात्, तदानीमेव जनाः मन्यन्ते. तो संस्कृतस्य मूलं यदस्ति तद् दृढीकर्तव्यं. तेन सह अन्य जनैः सह अस्माकं संवादः स्यात्. तो संस्कृत studies at the backdrop of NEP and in the context of new age education, we should really look forward. And past was great. Present is we are celebrating. Hirakotsavah jayate, and we have great time ahead. Yatah prapanchasya bharatasya aspiration parivartanam jatam. Now India is towards becoming Bharat. So Bharati mantara bharatam katham bhavet. Bharati mantara bharatam katham bhavet. Atah भारतोत्सवो नाम भारतीय उत्सवः. अस्मिन् प्रसंगे एकमेव पद्यम् उक्त्वा मया प्राचीनं किञ्चित् पद्यं कदाचित् रचितं तदहं सर्वत्र किञ्चित् कथयामि. संस्कृतं सर्वसंसेव्यम्. आज मुझे बहुत अच्छा लगा. आपका टाइटल क्या था? संस्कृतं जनाय. जनाय. वो संस्कृतं केवल पंडित जनाय नास्ति, जनाय. इट्स कॉमन है. जनाय. संस्कृतं जनाय. संस्कृतं सर्वसंसेव्यम्. भविष्यं संस्कृताश्रितम्. भारत बनाना है तो भारतीय के साथ बनाना है. नवोन्मेष नवाचाराः समाश्रित परंपरा. यदि बीज नहीं है तो नवोन्मेष नहीं होता है. तो बीज संस्कृत है, उसके लिए पृथक पोषण नहीं चाहिए. हम जैसे अभी हमारा समाज का पोषण है, इसलिए मैं बताता हूँ हमेशा सबको, डोंट लुक एट गवर्नमेंट, डोंट लुक एट द एडमिनिस्ट्रेशन. प्लीज, सोसाइटी इज रेडी एंड वॉट एवर इज गिवन बाय सोसाइटी दैट इज ह्यूज फॉर अस. एंड if societal acceptance यावत् पर्यन्तं जनाः तत् स्वीकुर्वन्ति तावत् पर्यन्तं कोऽपि तत् नाशयितुं न शक्नोति. भारतस्य प्रत्येकं प्रजा संस्कृतविषये यदि आदरं भजेत् तथा अस्माभिः किञ्चित् करणीयं. तदर्थं हीरकमहोत्सवस्य अयं प्रसङ्गः नूतनसङ्कल्पाय भूयात् इत्युक्त्वा पुनरेकवारं विभागस्य प्राचीनानां समेषाम् आचार्याणां योगदानं स्मारं अधुनातनाचार्याणाम् उत्साहञ्च वर्धयन् भविष्यतां सर्वेषां छात्राणाञ्च प्रेरणाञ्च कुर्वन् विरमामि विस्तरात्. Before coming here, I spoke to Professor Ravindra Kulkarni, Honorable Vice Chancellor of Mumbai University, and he personally, 3 days back, he personally welcomed me. And today when I spoke to him, he was very much happy that I'm participating in this conference. And he has wholeheartedly appreciated the work being conducted by the department.
and I know him for last 6-7 years because we were together, we were colleagues in the Vice Chancellor's group. So he is very much closely, he's fond of Sanskrit Abhimanishu Anitamaha, and he is very much happy about the department's activity, and he requested me to sign an MOU with the Mumbai University for development of Sanskrit and IKS. And I happily accepted the offer given by Vice Chancellor, and I request the head of the department and other my faculty colleagues to take it forward, and Central Sanskrit University is happy to be associated with Department of Sanskrit and Mumbai University. मान्य 30 वर्षाणि अपि अधिकं डिपार्ट्मेण्ट् विभागे अत्र संस्कृतविभागे मया अध्यापनं कृतमस्ति. 1982 to 2016, more than 30 years I have been visiting faculty here. I want to quote a verse from Pandit Raj Jagannath, who describes the learned people here and in the audience. He says, Anya jagat hitamayi manasa pravrittihi. Anya jagat hitamayi manasa pravrittihi. Anyaiva kaapi rachana vachanavalinam. Anyapi kaapi rachana vachanavalinam. Anya akriti arya hridya. Anya akriti arya hridya. विद्यावतां सकलमेव गिराम दवीयः. अस्तु. धन्यवादाः. वर्खेडी महोदयस्य भाषणम् उद्बोधकं मार्गदर्शनपरं प्रेरकं खलु. धन्यवादाः महोदय. अधुना अहं धन्यवादान् वितरितुं सहयोगी प्राध्यापिकां डॉक्टर सुचित्रा ताजणे महोदयां प्रार्थये. आभार प्रदर्शन हे नेहमी कार्यक्रमाच्या अंती असते हे सगळ्यांनाच माहिती आहे. पण आत्ता काही अजून कार्यक्रम संपलेला नाहीये, त्यामुळे आत्ता फक्त आत्ताच्या कार्यक्रमापुरते मी या ठिकाणी आभार व्यक्त करणार आहे. त्यानंतर आपला पुढचा कार्यक्रम हा पुन्हा सुरू राहील. आता हा जो काही आभाराचा कार्यक्रम आहे हाही थोडा वाकड्या वळणाने वेगळ्या वळणाने मी इथे करण्याचा प्रयत्न केला. कारण त्या दिवशी मी माझ्या मुलाला सांगत होती, छोट्याच्या 8 वर्षाचा आहे तो, आणि त्याला मी सांगत असताना म्हटलं आमच्या शाळेचा ना वाढदिवस आहे. कारण त्याला 60 इयर डायमंड ज्युबिली म्हणजे काय हे कळत नव्हतं. आणि मी म्हटलं शाळेचा वाढदिवस आहे. मग म्हटलं जर हा शाळेचा वाढदिवस आहे आणि जर संस्कृत विभागच बोलू लागला, आपण मराठीमध्ये इंग्रजीमध्ये निबंध लिहिताना म्हणतो वृक्ष बोलू लागला तर, झाड बोलू लागलं तर, तसंच जर माझा संस्कृत विभाग बोलू लागला तर नेमका तो काय म्हणेल. तर त्याच्या वतीनेच मी या ठिकाणी धन्यवाद करायला उभी राहिलेली आहे. कवी नसे मी परी गुंफुनी शब्द फुला. कवी नसे मी परी गुंफुनी शब्द फुला. अंतरीच्या भावनांची गुंफली ही आभारमाला. मी मुंबई विद्यापीठातील संस्कृत विभाग बोलतो. ऑलरेडी इथे सगळे छंदोबद्ध काव्य करणारे वक्ते आहेत. मी मात्र मुक्त छंदातली आहे आणि त्यामुळे इथे छंदाला कुठेही तुम्ही लावू नका. आज असे माझीसाठी, आता संस्कृत विभाग बोलतोय, आज असे माझीसाठी वळून पाहता पाठी. दिसे मजते दिवस नसे घरटे संसारासाठी. उघड्यावरी फिरे बाळ माझे रानडे भवनी इकडे तिकडे. 3 खोल्यांचेच होते घरटे माझे. वाट न चुकावी बाळे हीच होती भीती तिकडे. वाट न चुकावी बाळे हीच होती भीती तिकडे. परी बाळांना घरट्याविन सांभाळणे होई कठीण.
करिता माझ्या संसार स्वप्नासाठी झटले माहुली करादी. प्रयत्न फळले स्वप्न सत्यात साकारले. आज दिमाखात रामकृष्ण बजाज संस्कृत भवन उभे ठाकले. आज दिमाखात रामकृष्ण बजाज संस्कृत भवन उभे ठाकले. आज माझ्या साठी असे हे संस्कृत भवन पाठी. आपण आलात सगळे माझ्या साठीच्या साठी. नसे आज काही उणे तिकडे. 500 बाळे बागडती इकडे तिकडे. 500 बाळे बागडती इकडे तिकडे. माझ्या साठीच्या साठी नाय आली मायमाऊली. मायमाऊली म्हणजे सन्माननीय डॉक्टर रवींद्र कुलकर्णी, कुलगुरू, मुंबई विद्यापीठ. तिच्याच बळे मी सक्षम उभी ठाकली. मायमाऊली म्हणे आशीर्वाद रूपी. घे भरारी दिगंतापरी. माझ्या साठी पाहुनी माय भगिनी उभी राहिली पाठी. आता ही माय भगिनी म्हणजे कोण? डॉक्टर श्रीनिवास वरखेडी, कुलगुरू, केंद्रीय संस्कृत विश्वविद्यालय, दिल्ली. आणि ते काय म्हणतात? असेल जर काही आडकाठी. योजनारूपी मी सदैव आहे पाठी. माय माऊलीस ना आवडे. माय माऊलीचे धन्यवाद. परी असे रीत भात आपल्याकडे. कार्यक्रम न संपे देता आभार गडे. म्हणून ही साभार आभार शृंखला. माय माऊलीनी माय भगिनी रूपे उपस्थित कुलगुरू मान्यवरांचे शतशः धन्यवाद. मुंबई विद्यापीठातली साठी माझी उलटली. जरी झाली मी साठीची तरी असे मी जगी शेकडो वर्षांची. कारण संस्कृत विभागमध्ये संस्कृत भाषा चालते आणि ती आजची नाही आहे, तर ती हजारो काळांची आहे. आणि म्हणून या ठिकाणी म्हटलंय की जरी झाली मी साठीची तरी असे मी जगी शेकडो वर्षांची. अस्तित्व माझे आज मीच निहाळले. भारत भूदेवी महाराष्ट्री मी कसे फुलले. महाराष्ट्राच्या इतिहासात आजच आपण तिचा उल्लेख बघितलं आणि त्यामुळे त्याच्यानुसार ती काय म्हणते आहे? अस्तित्व माझे आज मीच निहाळले. भारत भूमी देही महाराष्ट्री मी कसे फुलले. काल आज नि उद्याही मी असेच बहरले. अस्तित्व माझे अमर राहील हे जाणवले. भूतकाळातच नाही तर मी नटली आधुनिकतेतही. प्राचीन अर्वाचीन रंगी मी जाहले रंगबिरंगी. बाळे माझी गुण्या गोविंदे. आनंदती येथे नांदती तेथे. संस्कृत नांदे जेथे. वाढवी श्रेय तिचे. धन्यवाद साऱ्यांचे ज्यांनी साठी केली कामे वेळोवेळी. नि तत्परते सवे उभे ते पाठी. यामध्ये सगळ्यांचा समावेश होतो. विद्यार्थी, शिक्षकेतर कर्मचारी, GAD, फिरोजशाह मेहता भवनदाता, चित्रीकरण करता, या सर्वांनाच धन्यवाद. आणि अन्नदाता हा सुद्धा त्यामध्ये आलेला आहे. राहिले असेल जर कोणी, यातूनही कोणी जर सुटलं असेल तर, राहिले असेल जर कोणी करावे माफी मोठ्या मणी. आपणच खरे सहृदय सुजनी. सन्माननीय वरखेडी सरानुमते. हिरकरूपी मज जतन करा. संस्कृत प्राकृत पाली जवळ करा. निश्चितच वाढवू या विचारा. विश्वास मज माझ्या विभागातील शिक्षक पेलतील धुरा. आपण आलात माझ्या साठीच्या करिता धन्यवाद करी मी आपल्यासाठी. धन्यवाद.
थँक्यू ताजणे मॅडम, कविता रूपी आभार मानल्याबद्दल. Now we are starting the cultural events. I request all the dignitaries to take a seat in the seating rows in front of the stage. Thank you.